रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहिता निशाचरचमूः रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। नीति गुप्ता भगिनी। नमो नमः भगिनी। नमो नमः। यद्यप्ते तेन पश्यन्ति लोभोपहतचेतसः कुलक्षये कृतं दोषं मित्रद्रोहे च पातकम्। यद्यप्येतेन पश्यन्ति। यद्यप्येते न पश्यन्ति लोभोपहत चेतसः। लोभोपहत चेतसः कुलक्षय कृतं दोषं। कुलक्षय कृतं दोषं। कुलक्षय कृतं दोषं मित्रदोहे च पातकम्। आम्, सम्यक्, धन्यवाद। सुजाता देशमुख भगिनी। आम्, कथं न नेयमस्माभिः आपादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन। उत्तमम्। प्रमोद महोदय। प्रमोद महोदय। कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं धर्मे नष्टे कुलं कृत्स्नम्। It is not kra mahodaya, it is kritsnam. Okay. धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत कृत्स्नम्। शरी। अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसंकरः। उत्तमम्। संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः। श्लोक। संकरो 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 नरकायैव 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 कुलघ्नानां कुलघ्नानां कुलघ्ना। कुलस्य च। कुलस्य च। कुलस्य च। पतन्ति। पतन्ति। Again. पतन्ति। पतन्ति। पितरो। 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 ह्येषां। येषां। येषां। लुप्तपिण्डोद। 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 कक्रियाः। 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 उत्तमं। शाश्वत। सङ्करो। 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 नरकायैव। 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 कुलघ्नानां। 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 कुलस्य च। कुलस्य च। कुलस्य च। पतन्ति। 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 पितरो ह्येषां। पितरो ह्येषां। पितरो ह्येषां। लुप्तपिण्डोदकक्रियाः। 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 पिण्डोद। लुप्तपिण्डोदकक्रियाः। लुप्तपिण्डोदकक्रियाः। उत्तमं। मोहना भगिनी। सङ्करो नरकायैव। सङ्करो नरकायैव। सङ्करो नरकायैव। कुलघ्नानां कुलस्य च। कुलघ्नानां कुलस्य च। कुलघ्नानां कुलस्य च। आं भगिनी, this इघ् has to be stressed. कुलघ्नानां। कुलघ्नानां कुलस्य च। कुलघ्नानां कुलस्य च। पतन्ति पितरो ह्येषां। पतन्ति पितरो ह्येषां। पतन्ति पितरो ह्येषां। पतन्ति ल पतन्ति। पतन्ति पितरो ह्येषां। पतन्ति पितरो ह्येषां। लुप्तपिण्डोदकक्रियाः। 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 उत्तमं। रमादेवी भगिनी। सङ्करो नरकायैव कुलघ्नानां कुलस्य च। सङ्करो नरकायैव कुलघ्नानां कुलस्य च। सङ्करो नरकायैव कुलघ्नानां कुलस्य च। पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः। पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः। पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः। उत्तमं। दिलीप महोदय। सङ्करो नरकायैव कुलघ्नानां कुलस्य च। पतन्ति पितरो ह्येषां लुप्त। रक्तपिण्डोदकक्रियाः। शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः। उत्तमं। स्वरित। धन्यवादः। शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः। उत्तमं। प्रिया भगिनी। आम्। शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः। ह्येषां। एक मिनिट, माझा स्क्रीन दिसत नाही। जयश्री रिपीट कर सकती हो? पतन्ति पितरो ह्येषां। पतन्ति पितरो येषां। आम्, उत्तमं। राधा भगिनी। शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः। आं भगिनी, this ig has to be stressed. कुलघ्नानां। कुलघ्नानां। अस्तु, उत्तमं। पद्मजा राज्यगुरु भगिनी। शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः। उत्तमं। भक्ति। आम्। शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः। उत्तमम्। अस्तु। प्रीति भगिनी। दोषैरेतैः कुलघ्नानां। दोषैरेतैः कुलघ्नानां। दोषैरेतैः कुलघ्नानां। आं भगिनी, here there is a ih sound. दोषैरेतैः कुलघ्नानां। दोषैरेतैः कुलघ्नानां। And this ig has to be stressed. कुलघ्नानां। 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 आम् आम्, करेक्ट् भगिनी। One more time. दोषैरेतैः कुलघ्नानां। दोषैरेतैः कुलघ्नानां। Can you repeat it again? दोषैरेतैः कुलघ्नानां। Just practice this भगिनी। कुलघ्नानां। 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 वर्ण। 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 शङ्कर। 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 कारकैः। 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 उत्साद्यन्ते। उत्सादयन्ते। उत्सादयन्ते। उत्साद्यन्ते। उत्सादयन्ते। उत्सादयन्ते। जाति। उत्सादयन्ते। जातिधर्माः। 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 आं भगिनी, this the has to be stressed. जातिधर्माः। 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 कुलधर्माश्च। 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 शाश्वताः। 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 उत्तमं। हेमलता भगिनी। Thank you बेटा। दोषैरेतैः कुलघ्नानाम्। All the best. Hemlata भगिनी। अस्तु। नीलवेणी भगिनी। दोषैरेतैः कुलघ्नानाम्। दोषैरेतैः कुलघ्नानाम्। तिला बोलताच येत नाही याच्यात। दोषैरेतैः कुलघ्नानाम्। भगिनी, in the इघ अळुतनु कुलघ्नानाम्। குலக்ஞானாம்। குலக்ஞானாம்। பிராக்டிஸ் பண்ணுங்க, வந்துரும். வர்ண। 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 சங்கர। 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 कारकैः। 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 उत्साद्यन्ते। उत्तास्यन्ते। उत्सात्यन्ते। उत्स्यात्तन्ते। उत्सात्तन्ते। तन्ते இல்ல महोदय। उत्साद्यन्ते। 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 जातिधर्माः। ஜாதிதர்மாக। ஜாதிதர்மாக। இது வந்து தி இல்ல மहोदय, தி। ஜாதி தர்மாக, த வந்து அழுத்தணும். ஜாதி தர்மாக। ஜாதி தர்மாக। தர்மாக। ஜாதி தர்மாக। ஜாதி தர்மாக। குலதர்மாश्च। குலதர்மாश्च। कुलधर्माश्च। शाश्वताः। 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 हा। शाश्वताः। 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 अस्तु, सम्यक्। श्री उमालक्ष्मी भगिनी। धन्यवादः। दोषैरेतैः कुलघ्नानाम्। दोषैरेतैः कुलघ्नानाम्। दोषैरेतैः कुलघ्नानाम्। वर्णसङ्करकारकैः। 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 नरकैः। उत्साद्यन्ते जातिधर्माः। उत्स्यादन्ते जातिधर्माः। उत्स्यादन्ते जातिधर्माः। उत्साद्यन्ते। उत्स्याद्यन्ते। स्या इल्ल भगिनी, उत्साद्यन्ते। उत्साद्यन्ते जातिधर्माः। धर्माः। उत्साद्यन्ते जातिधर्माः। कुलधर्माश्च शाश्वताः। कुलधर्माश्च शाश्वताः। कुलधर्माश्च शाश्वताः। शाश्वताः अल्ल, शाश्वताः। कुलधर्माश्च शाश्वताः। उत्तमम्। कुलधर्माश्च शाश्वताः। आम्, सम्यक्। उज्ज्वला भगिनी, दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः। दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः। One more time. Ujjwala Bhagini. Yes. First line again. दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः। उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। तमाम। बाकी बंसल। दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः। उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। बाकी बंसल। शरी। आम्, शरी वदतु। आम्, दोषैरेतैर्कुलघ्नानां वर्णसङ्करकारकैः। उत्सादन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। दोषैरेतैः कुलघ्नानां। दोषैरेतैर्कुलघ्नानां। I am hearing a ir sound. It is not doshairethair kulaghnanam. There is a half h sound. Doshairethair kulaghnanam. Doshairethair kulaghnanam. No, there is not ra over there. Say jihwa. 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 That ih, jihwa, that sound has to come in this visarga place. Okay. Try again. दोषैरेतैर्ह. Try. If we practice, it will come. Don't worry. Okay. Okay. अस्तु. सुजाता देशमुख भगिनी. आम्. दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः. उत्तमम्. अस्तु. I have sent the attendance link. Please mark your attendance. Bhagyalakshmi Bhagini. दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः. उत्तमं. जमुना भगिनी. जमुना भगिनी. दोषैरेतैर्कुलघ्नानां वर्णशङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः. आं भगिनी, सङ्करकारकैः. वर्णसङ्करकारकैः. आं, सम्यक्. वसन्ता भगिनी. दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः. आं भगिनी, दोषैरेतैः कुलघ्नानां. दोषैरेतैः कुलघ्नानां. आं, सम्यक्. प्रथमेश. Yes. दोषैरेतैर्कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः. दोषैरेतैः कुलघ्नानां. दोषैरेतैर्कुलघ्नानां. There is no ir sound here. It is ich. दोषैरेतैः कुलघ्नानां. दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः. सम्यक्. नीलं पटोले भगिनी. दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः. भगिनी, can you recite the first line again? दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः. आम्, उत्तमम्. श्रीलता भगिनी. आम्. दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। आम्, उत्तमं भगिनी। मृणल् कमत् भगिनी। धन्यवादः। आम्। दोषैरेतैः कुलघ्नानां वर्सङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। दोषैरेतैः कुलघ्नानां। दोषैरेतैः कुलघ्नानां। No. We should not pronounce that visargam like that while reciting. It is दोषैरेतैः कुलघ्नानां। दोषैरेतैः कुलघ्नानां। आम्, सम्यक्। वर्णसङ्करकारकैः। सम्यक्। उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। सम्यक्। अस्तु, समापयामः। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन। धन्यवादः सर्वेभ्यः। राम राम राम।